अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः, गायत्री छन्दः, आदित्यो देवता, हंसः सोऽहम्, अग्निनारायणयुक्तबीजं, ह्यल्लेखा शक्तिः, वियदादिसर्गयुक्तं कीलकं, चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। षट्वरारूढेन बीजेन षडङ्गरक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मध्वजाभजवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवस्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। सूर्य आत्मा जगतस्तु षष्ठं सूर्याद्वे खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञपर्जन्यो नमात्मा नमस्त आदित्या। त्वमेव प्रत्यक्षं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षं मृगासि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षं अथर्ववासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते, आदित्या भूमिर्जायते, आदित्यादापो जायन्ते, आदित्यान् ज्योतिर्जायते, आदित्याद्व्योमदिशे जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद्वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपसि, असावादित्यो ब्रह्मः। आदित्योऽन्तःकरणमनो बुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानसामानो दानोपानः प्राणः। आदित्यो वै श्रोत्र त्वक्षूरसनघ्राणाः। आदित्यो वै वाक्पाणि पादपायुपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गनन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे मृत्योर्मां पाहि। भ्राजयिष्णवे विश्वहेतवे नमः। सूर्याद्भुवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति। यसूर्यसोऽहमेव च। चक्षुर्देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चातात् सविता पुरस्तात् सवितोत्तरातात् सविता धरातात् सविता नः सुवत सर्वता आतिं सविता नो रासदां दीर्घमायुः। ॐ इत्येकाक्षरं ब्रह्म घृणीरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि। एतस्यैव सूर्यास्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति, स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधीन् भयात् प्रमुच्यते। अलक्ष्मीर्नश्यति, अभक्षभक्षणात् पूतो भवति, अगम्यागमनात् पूतो भवति, पतितसम्भाषणात् पूतो भवति, असत्सम्भाषणात् पूतो भवति। मध्याह्ने सुराभिमुखः पठेत्। सद्योत्पन्नपञ्चमहापापात् प्रमुच्यते। शेषां सावित्रीं विद्यां च किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागप्रातः पठति स भाग्यवाग् जयते। पशून् विदन्ति वेदार्थं लभते। त्रिकालमेतज्जप्त्वा क्रतुशतफलवमाप्नोति। यो हस्तादित्ये जपति संहां मृत्युं तरति य एवं वेद इत्युपनिषद। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः।